ॐ जयन्ते मङ्गला महाकाली दुर्गा शिवानिकां काम्पोधिपतिनीं महामाये जन्मासुराजिरत्तसंवृत्तदेवीं च प्रगणनां प्रभेतशवकापिनीं नमाम्यहं सर्वत्रितैरकरजोपपानीं श्रीकालीगण्डकी स्नानं समर्पयामि। सर्वैर्जारतारार्थं सर्वैकरोपधोरतदा बुद्ध्यां प्रपतिनीं महामाये सुमङ्गला शुभोदरिणीं श्रीमध्योपकाली गण्डकी योगाशिवासिनीं विद्यात्परासुरतरङ्गिते तराळवदनीं बृहत्तदेन मधुसन्त्रसो मधुस्नानः मधुभद्रते गन्धत्ता च तेतगन्धस्नानस्य आचारं वन्दे शिवाजमहाकालीं रमलां रत्नगोतारैव तद्देवीं च वृषभारूढायथः नन्दिरूपायसे नमः। सर्वप्रचण्डविप्रदेशोप सर्वत्र गन्धोकपक्षारिकां प्रगन्धशालिनी देवीं च रहित्रानं रपोशिभः शिवत्राणि शिवां देवीं रत्नगोधारिणात्तचिन्तिताः सर्वसंयोपचारत्व सर्वत्रयम्बकेनं धीरस्नानः धीरं यतगतं ते देवीं मृगुवेतशां कवीं महाकालीरमलां देविनीं कात्यायनीं जयकुमारिकां गोपत्रे सर्वसर्वाणि सर्वत्र जानिं रात्रिकां कालरात्रिकरङ्कैफां देविनीं स्वेदः सर्ववेदसे महारात्रि महामायी सुमो देवी सुमुत्रजा समुद्रभण्डारसुरागस्ते सुराजदैवां सर्वकारिणीं कारुण्यव्यसां देवीं महातीरस्नानः मतुस्नानस्य मदन्द्रैकदेवीं च मधुरथाङ्ग्रमनोन्मयां ब्रह्मानिकावशां देवीं महामाये सुमातरिणीं सर्वतारुण्योपचारज्ञां यज्ञः सर्ववेदसे प्रमलो रत्नधरपीठां सर्वपीठाधिवासिनीं इन्दद्वारसर्वशक्तिः सर्वमय्येषु माते महामायेषु सर्वरत्नाश्रितारमणायः।